मित्राणि नमस्कारः। दशमीश्रेण्याः मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयम् अभ्यासपुस्तकस्य पञ्चमाभ्यासस्य ख-भागे कर्तृकर्मवाच्यसम्बद्धं तृतीयाभ्यासं पठामः। अस्मिन् अभ्यासे अ, ब, स इति त्रयः भागाः सन्ति। क्रमशः वयम् एतान् भागान् पठामः। अधुना तृतीयाभ्यासस्य अभागं पठामः। अधोलिखितेषु वाक्येषु कर्तृपदं कर्मवाच्ये परिवर्त्य लिख्यताम्। अत्र क-भागे कर्तृवाच्यस्य वाक्यानि प्रदत्तानि सन्ति। अपि च ख-भागे कर्तृपदरहितं कर्मवाक्यस्य रिक्तस्थानयुक्तानि वाक्यानि प्रदत्तानि सन्ति। एतेषु रिक्तस्थानेषु कर्तृपदं कर्मवाच्ये परिवर्त्य लेखनीयम् अस्ति। यथा भक्तः गीतां पठति। एतत् वाक्यं कर्तृपदस्य अस्ति। द्वितीयं वाक्यं कर्तृपदरहितम् अस्ति। यथा गीता पठ्यते इति। अस्मिन् वाक्ये रिक्तपदस्य स्थाने कर्तृपदं कर्मवाच्ये परिवर्त्य लेखनीयम् अस्ति। भक्तः गीतां पठति। अस्मिन् वाक्ये कर्तृपदम् अस्ति भक्तः इति। कर्मवाच्ये कर्तृपदे तृतीया विभक्तिः भवति। भक्तशब्दस्य तृतीया विभक्तेः एकवचने रूपं भवति भक्तेन इति। अतः रिक्तस्थाने भक्तेन इति कर्तृपदयोजनेन वाक्यं भवति भक्तेन गीता पठ्यते इति। अधुना अग्रिमं वाक्यं पठामः। शिष्याः गुरून् नमन्ति इति कर्तृवाच्यस्य वाक्यम्। गुरवः नम्यन्ते इति कर्मवाच्यस्य वाक्यम्। शिष्याः गुरून् नमन्ति। अत्र कर्तृपदं किमस्ति? अत्र कर्तृपदं शिष्याः इति अस्ति। शिष्याः इति कर्तृपदे का विभक्तिः किञ्च वचनम् अस्ति? शिष्याः इति कर्तृपदे प्रथमा विभक्तिः बहुवचनञ्च अस्ति। कर्मवाच्ये कर्तृपदस्य का विभक्तिः भवति? कर्मवाच्ये कर्तृपदस्य तृतीया विभक्तिः भवति। शिष्याः इति शब्दस्य तृतीया विभक्तेः बहुवचने किं रूपं भवति? कर्मवाच्ये कर्तरि तृतीया विभक्तिः भवति। अतः एव शिष्याः इति शब्दस्य तृतीया विभक्तेः बहुवचने शिष्यैः इति रूपं भवति। अधुना पूर्णं वाक्यं भवति शिष्यैः गुरवः नम्यन्ते इति। अग्रिमं वाक्यम् अस्ति पुत्रः जनकं सेवते इति कर्तृवाच्यस्य वाक्यम्। जनकः सेव्यते इति कर्मवाच्यस्य वाक्यम्। पुत्रः जनकं सेवते इत्यस्मिन् वाक्ये कर्तृपदं किमस्ति? अस्मिन् वाक्ये पुत्रः इति कर्तृपदम् अस्ति। पुत्रः इति कर्तृपदस्य कर्मवाच्ये किं रूपं भवति? पुत्रः इति कर्तृपदस्य कर्मवाच्ये पुत्रेण इति रूपं भवति। पुत्रेण इति कर्तृपदयोजनेन वाक्यं भवति पुत्रेण जनकः सेव्यते इति। अग्रिमं वाक्यं वर्तते अहं पत्रं लिखामि इति कर्तृवाच्यस्य वाक्यम्। पत्रं लिख्यते इति कर्मवाच्यस्य वाक्यम्। अहं पत्रं लिखामि। अस्मिन् वाक्ये कर्तृपदम् अहम् इति। अहम् इति कर्तृपदस्य कर्मवाच्ये किं रूपं भवति? अहम् इति कर्तृपदस्य कर्मवाच्ये मया इति रूपं भवति। रिक्तस्थाने मया इति योजनेन वाक्यं भवति मया पत्रं लिख्यते इति। अग्रिमं वाक्यं पश्यामः। त्वं कवितां शृणोषि
इति कर्तृवाच्यस्य वाक्यम्। कविता श्रूयते इति कर्मवाच्यस्य वाक्यम्। त्वं कवितां शृणोषि इत्यस्मिन् वाक्ये कर्तृपदं किम्? अस्मिन् वाक्ये त्वम् इति कर्तृपदम्। त्वम् इति कर्तृपदस्य कर्मवाच्ये किं रूपं भवति? त्वम् इति कर्तृपदस्य कर्मवाच्ये त्वया इति रूपं भवति। रिक्तस्थाने त्वया इति पदस्य योजनेन त्वया कविता श्रूयते इति वाक्यं भवति। अधुना तृतीयाभ्यासस्य ब-भागं पठामः। अधोलिखितेषु वाक्येषु कर्मपदं परिवर्त्य रिक्तस्थानपूर्तिः क्रियताम्। आभागे वयं कर्तृपदं कर्मवाच्ये परिवर्त्य लिखितवन्तः। अस्मिन् भागे वयं कर्मपदं परिवर्त्य रिक्तस्थाने लिखामः। अवगतः खलु विषयः? कर्मवाच्ये कर्मपदस्य प्रथमा विभक्तिः भवति इति सर्वदा स्मरणे भवतु। उदाहरणं यथा अहं लोभं त्यजामि इति कर्तृवाच्यस्य वाक्यम्। मया त्यज्यते इति कर्मवाच्यस्य वाक्यम्। अस्मिन् वाक्ये कर्मपदं नास्ति। कर्मपदस्य स्थाने रिक्तस्थानं प्रदत्तम् अस्ति। अस्मिन् रिक्तस्थाने कर्तृवाच्यस्य कर्मपदं परिवर्त्य लेखनीयम्। अहं लोभं त्यजामि। अस्मिन् वाक्ये कर्मपदं किम्? अस्मिन् वाक्ये लोभम् इति कर्मपदम्। कर्तृवाच्ये कर्मपदस्य का विभक्तिः भवति इति स्मरन्ति खलु? कर्तृवाच्ये कर्मपदस्य द्वितीया विभक्तिः भवति। कर्मवाच्ये कर्मपदस्य का विभक्तिः भवति इति स्मरन्ति खलु? कर्मवाच्ये कर्मपदस्य प्रथमा विभक्तिः भवति। लोभम् इति कर्मपदस्य प्रथमा विभक्तेः किं रूपं भवति? लोभम् इति कर्मपदस्य प्रथमा विभक्तेः लोभः इति रूपं भवति। रिक्तस्थाने लोभः इति पदपूरणेन वाक्यं भवति मया लोभः त्यज्यते इति। अधुना प्रथमं वाक्यं पश्यामः। आचार्याः छात्रान् उपदिशन्ति इति कर्तृवाच्यस्य वाक्यम्। आचार्यैः उपदिश्यन्ते इति कर्मवाच्यस्य वाक्यम्। आचार्याः छात्रान् उपदिशन्ति इत्यस्मिन् वाक्ये कर्मपदं किम्? अस्मिन् वाक्ये छात्रान् इति कर्मपदम्। छात्रान् इति कर्मपदस्य कर्मवाच्ये रूपं किम्? छात्रान् इति कर्मपदस्य कर्मवाच्ये छात्राः इति प्रथमान्तं रूपं भवति। रिक्तस्थाने छात्राः इति कर्मपदपूरणेन वाक्यं भवति आचार्यैः छात्राः उपदिश्यन्ते इति। जनाः प्रदर्शनीं पश्यन्ति इति कर्तृवाच्यस्य वाक्यम्। जनैः दृश्यते इति कर्मवाच्यस्य वाक्यम्। जनाः प्रदर्शनीं पश्यन्ति इत्यस्मिन् वाक्ये कर्मपदं किम्? अस्मिन् वाक्ये प्रदर्शनीम् इति कर्मपदम् अस्ति। प्रदर्शनीम् इति कर्मपदस्य कर्मवाच्ये रूपं किम्? प्रदर्शनीम् इति कर्मपदस्य कर्मवाच्ये प्रदर्शनी इति प्रथमान्तं रूपम्। रिक्तस्थाने प्रदर्शनी इति कर्मपदस्य योजनेन वाक्यं भवति जनैः प्रदर्शनी दृश्यते इति। अग्रिमं वाक्यं पश्यामः। त्वं पुरस्कारं गृह्णासि इति कर्तृवाच्यस्य वाक्यम्। त्वया गृह्यते इति कर्मवाच्यस्य वाक्यम्। त्वं पुरस्कारं गृह्णासि। अस्मिन् वाक्ये कर्मपदं किम्? पुरस्कारम् इति कर्मपदम् अस्ति। पुरस्कारम् इति कर्मपदस्य कर्मवाच्ये रूपं किम्? पुरस्कारम् इति कर्मपदस्य कर्मवाच्ये पुरस्कारः इति
प्रथमान्तं रूपम्। रिक्तस्थाने पुरस्कारः इति कर्मपदयोजनेन वाक्यं भवति त्वया पुरस्कारः गृह्यते इति। अग्रिमं वाक्यं पश्यामः। छायाकारः छायाचित्रं रचयति इति कर्तृवाच्यस्य वाक्यम्। छायाकारेण रच्यते इति कर्मवाच्यस्य वाक्यम्। छायाकारः छायाचित्रं रचयति इत्यस्मिन् वाक्ये कर्मपदं किम्? अस्मिन् वाक्ये छायाचित्रम् इति कर्मपदम्। कर्मपदस्य का विभक्तिः अस्ति? कर्मपदस्य द्वितीया विभक्तिः अस्ति। छायाचित्रम् इति कर्मपदस्य कर्मवाच्ये रूपं किम्? छायाचित्रम् इति कर्मपदस्य छायाचित्रम् इत्येव प्रथमान्तं रूपं भवति। किमर्थं छायाचित्रम् इत्येव भवति? छायाचित्रम् इति शब्दः नपुंसकलिङ्गे अस्ति। अतः अस्य रूपाणि प्रथमाविभक्तेः द्वितीयाविभक्तेः च समानानि भवन्ति। अतः अत्र छायाचित्रम् इत्येव भवति। अधुना तृतीयाभ्यासस्य स इति भागं पठामः। कर्मवाच्यस्य वाक्येषु क्रियापदानि लिखित्वा रिक्तस्थानानि पूरयत। अत्र कर्तृवाच्यस्य वाक्यानि तथा च कर्मवाच्यस्य वाक्यानि प्रदत्तानि सन्ति। कर्मवाच्यस्य वाक्येषु क्रियापदानि न प्रदत्तानि सन्ति। क्रियापदानां स्थाने रिक्तस्थानं प्रदर्शितम् अस्ति। रिक्तस्थानेषु कर्तृवाच्यस्य क्रियापदानि कर्मवाच्ये परिवर्त्य लेखनीयम् अस्ति। यथा मेघाः जलं वर्षन्ति इति कर्तृवाच्यस्य वाक्यम्। मेघैः जलम् इति कर्मवाच्यस्य वाक्यम्। अत्र क्रियापदस्य स्थाने रिक्तस्थानम् अस्ति। अस्मिन्नेव स्थाने कर्तृवाच्यस्य क्रियापदं परिवर्त्य लेखनीयम् अस्ति। कर्तृवाच्यस्य वाक्ये क्रियापदं वर्तते वर्षन्ति इति। वर्षन्ति इति क्रियापदं प्रथमपुरुषस्य बहुवचने अस्ति। कर्मवाच्ये क्रिया कर्मपदानुरूपा भवति। अपि च मूलधातुना सह य इति योजनीयं भवति। वर्षन्ति इति क्रियापदे वृष् इति धातुः अस्ति। वृष् इति धातुना सह य इति योजनेन वृष् य इति भवति। अग्रे कर्मपदानुरूपं पुरुषः वचनं च भवति। अस्मिन् वाक्ये जलम् इति कर्मपदं प्रथमपुरुषस्य एकवचने अस्ति। मूलधातुना सह प्रथमपुरुषस्य एकवचनस्य च ते इति प्रत्यययोजनेन वृष् य ते अर्थात् वृष्यते इति क्रियापदं भवति। वृष्यते इति क्रियापदस्य योजनेन वाक्यं भवति मेघैः जलं वृष्यते। कर्मवाच्ये यदा कर्मपदं द्विवचनस्य भवति तदा क्रियापि द्विवचनस्य भवति। यदा कर्मपदं बहुवचनस्य भवति तदा क्रियापि बहुवचनस्य भवति इति स्मरणे भवतु। अधुना एतानि वाक्यानि पश्यामः। उपकारी मानं न अभिलषति इति कर्तृवाच्यस्य वाक्यम्। उपकारिणा मानः न इति कर्मपदस्य वाक्यम्। उपकारी मानं न अभिलषति अस्मिन् वाक्ये क्रियापदं किमस्ति? अस्मिन् वाक्ये क्रियापदम् अभिलषति इति अस्ति। अभिलषति इति क्रियापदस्य कर्मवाच्ये किं रूपं भवति? अभिलषति इति क्रियापदस्य कर्मवाच्ये अभिलष्यते इति रूपं भवति। अभिलष्यते इति कथम्? वाक्ये अस्मिन् मानः इति कर्मपदम् एकवचनस्य अस्ति। अतः एव क्रियापदे अपि एकवचनम् अस्ति।
अभिलष्यते इति क्रियापदस्य योजनेन वाक्यं भवति उपकारिणा मानः न अभिलष्यते इति। अग्रिमं वाक्यं पश्यामः। राष्ट्रपतिः राष्ट्रं सम्बोधयति इति कर्तृवाच्यस्य वाक्यम्। राष्ट्रपतिना राष्ट्रम् इति कर्मवाच्यस्य वाक्यम्। सम्बोधयति इति क्रियापदे मूलधातुः कः? सम्बोधयति इति क्रियापदे सम् उपसर्गपूर्वकं बुध् इति मूलधातुः वर्तते। सम्बोधयति इति क्रियापदस्य कर्मवाच्ये क्रियारूपं किं भवति? सम्बोधयति इति क्रियापदस्य कर्मवाच्ये सम्बोध्यते इति क्रियारूपं भवति। क्रियापदस्य योजनेन वाक्यं भवति राष्ट्रपतिना राष्ट्रं सम्बोध्यते इति। अग्रिमं वाक्यं पश्यामः। छात्राः शिक्षिकाम् अभिनन्दन्ति इति कर्तृवाच्यस्य वाक्यम्। छात्रैः शिक्षिका इति कर्मवाच्यस्य वाक्यम्। छात्राः शिक्षिकाम् अभिनन्दन्ति इत्यस्मिन् वाक्ये क्रियापदं किम्? अस्मिन् वाक्ये क्रियापदम् अभिनन्दन्ति इति वर्तते। अस्य क्रियापदस्य कर्मवाच्ये किं क्रियारूपं भवति? अस्य क्रियापदस्य कर्मवाच्ये अभिनन्द्यते इति रूपं भवति। अभिनन्दति इति क्रियापदे बहुवचनम् अस्ति। अभिनन्द्यते इत्यस्मिन् किमर्थम् एकवचनम्? कर्मवाच्ये क्रिया कर्मपदानुरूपा भवति। अस्मिन् वाक्ये शिक्षिका इति कर्मपदम् एकवचने अस्ति। अतः अभिनन्द्यते इति एकवचनान्तरूपं वर्तते। क्रियापदस्य योजनेन वाक्यं भवति छात्राभिः शिक्षिका अभिनन्द्यते। अग्रिमं वाक्यं पश्यामः। प्रधानमन्त्री वैज्ञानिकान् सम्मानयति इति कर्तृवाच्यस्य वाक्यम्। प्रधानमन्त्रिणा वैज्ञानिकाः इति कर्मवाच्यस्य वाक्यम्। प्रधानमन्त्री वैज्ञानिकान् सम्मानयति। अस्मिन् वाक्ये क्रियापदं किम्? अस्मिन् वाक्ये सम्मानयति इति क्रियापदम् अस्ति। अस्य क्रियापदस्य कर्मवाच्ये परिवर्त्य किं रूपं भवति? सम्मान्यन्ते इति रूपं भवति। सम्मानयति इति एकवचनान्तं क्रियापदम् अस्ति। सम्मान्यन्ते इति कथं बहुवचनान्तं क्रियापदम् अस्ति? पूर्वमपि उक्तं खलु कर्मवाच्ये क्रिया कर्मपदानुरूपा भवति इति। अत्र वैज्ञानिकाः इति कर्मपदं बहुवचने अस्ति। अतः सम्मान्यन्ते इति क्रियापदम् अपि बहुवचनस्य एव अस्ति। क्रियापदयोजनेन वाक्यं भवति प्रधानमन्त्रिणा वैज्ञानिकाः सम्मान्यन्ते इति। अधुना चतुर्थम् अभ्यासं पठामः। सुधा एका स्वस्था कन्या अस्ति। तस्याः दिनचर्या नियमिता अस्ति। तस्याः दिनचर्यां ज्ञातुम् अधः मञ्जूषायाः क्रियापदानि विचित्य रिक्तस्थानानि पूर्यन्ताम्। अस्मिन् अभ्यासे सुधायाः दैनिककार्याणि प्रदर्शितानि सन्ति। सर्वेषां वाक्यानां क्रियापदानि मञ्जूषायां प्रदत्तानि सन्ति। मञ्जूषायाः क्रियापदानि विचित्य एव रिक्तस्थानानि पूरणीयानि। मञ्जूषायाम् एतानि क्रियापदानि सन्ति। क्षाल्यन्ते, आरोप्यन्ते, उद्यते, पीयते, गृह्यते, पठ्यते, खाद्येते, क्रियते, स्मर्यते। अधुना वाक्यानि पश्यामः। प्रथमं वाक्यम् अस्ति सुधया प्रत्यूषे उद्यानं गत्वा व्यायामः इति वाक्यं वर्तते। अस्मिन् वाक्ये व्यायामः इति कर्मपदम् अस्ति। व्यायामः काचित् क्रियाविशेषः वर्तते।
अतः क्रियापदम् अपि तादृशम् अपेक्षितम्। अत्र क्रियाविशेषं क्रियापदं किम्? अत्र क्रियाविशेषं क्रियापदं क्रियते इति वर्तते। रिक्तस्थाने क्रियते इति क्रियापदस्य योजनेन वाक्यं भवति सुधया प्रत्यूषे उद्यानं गत्वा व्यायामः क्रियते इति। अधुना द्वितीयं वाक्यं पश्यामः। सुधया प्रातः दुग्धम् इति वाक्यं वर्तते। अस्मिन् वाक्ये कर्मपदं दुग्धम् इति अस्ति। दुग्धं पानार्थं भवति, अतः क्रियापदम् अपि तादृशम् एव अपेक्षितम् अस्ति। अत्र पानार्थकं क्रियापदं किम्? अत्र पानार्थकं क्रियापदं पीयते इति वर्तते। रिक्तस्थाने पीयते इति क्रियापदस्य पूरणेन वाक्यं भवति सुधया प्रातः दुग्धं पीयते इति। अधुना अग्रिमं वाक्यं पश्यामः। सुधया नित्यं दुग्धेन सह कदलीफले अपि इति वाक्यं वर्तते। अस्मिन् वाक्ये कदलीफले इति कर्मपदम् अस्ति। कदलीफलं खादितुं भवति, अतः क्रियापदम् अपि तादृशम् एव अपेक्षितम् अस्ति। अत्र खादनार्थकं क्रियापदं किम्? अत्र खादनार्थकं क्रियापदं खाद्येते इति वर्तते। रिक्तस्थाने खाद्येते इति क्रियापदस्य पूरणेन वाक्यं भवति सुधया नित्यं दुग्धेन सह कदलीफले अपि खाद्येते इति। एवमेव अन्येषु वाक्येषु अपि क्रियापदानि पूरयामः। अग्रिमं वाक्यं पश्यामः। सुधया भोजने सन्तुलिताहारः इति वाक्यं वर्तते। अस्मिन् वाक्ये किं क्रियापदं पूरयामः? अस्मिन् वाक्ये गृह्यते इति क्रियापदं पूरयामः। रिक्तस्थाने गृह्यते इति क्रियापदस्य पूरणेन वाक्यं भवति रिक्तस्थाने गृह्यते इति क्रियापदस्य पूरणेन वाक्यं भवति सुधया भोजने सन्तुलिताहारः गृह्यते इति। अग्रिमं वाक्यम् अस्ति सुधया गृहवाटिकायां वृक्षाः इति वाक्यं वर्तते। अस्मिन् वाक्ये किं क्रियापदं पूरयामः? अस्मिन् वाक्ये आरोप्यन्ते इति क्रियापदं पूरयामः। आरोप्यन्ते इति क्रियापदस्य पूरणेन वाक्यं भवति सुधया गृहवाटिकायां वृक्षाः आरोप्यन्ते इति। अग्रिमं वाक्यं वर्तते सुधया स्ववस्त्राणि स्वयम् इति। अस्मिन् वाक्ये किं क्रियापदं पूरयामः? अस्मिन् वाक्ये क्षाल्यन्ते इति क्रियापदं पूरयामः। क्षाल्यन्ते इति क्रियापदस्य योजनेन वाक्यं भवति सुधया स्ववस्त्राणि स्वयं क्षाल्यन्ते इति। अग्रिमं वाक्यं वर्तते सुधया नित्यं समये इति। अत्र किं क्रियापदं पूरणीयम्? अत्र पठ्यते इति क्रियापदं पूरणीयम्। पठ्यते इति क्रियापदस्य योजनेन वाक्यं भवति सुधया नित्यं समये पठ्यते इति। अग्रिमं वाक्यम् अस्ति सुधया सायमपि ईश्वरः इति। अस्मिन् वाक्ये किं क्रियापदं पूरणीयम्? अस्मिन् वाक्ये स्मर्यते इति क्रियापदं पूरणीयम्। स्मर्यते इति क्रियापदस्य योजनेन वाक्यं भवति सुधया सायमपि ईश्वरः स्मर्यते। अन्तिमं वाक्यं पश्यामः। सुधया कदापि असत्यं न इत्यस्मिन् किं क्रियापदं पूरयामः? इत्यस्मिन् उद्यते इति क्रियापदं पूरयामः। उद्यते इति क्रियापदं वद् धातोः अस्ति। उद्यते इति क्रियापदस्य पूरणेन किं वाक्यं भवति? उद्यते इति क्रियापदस्य पूरणेन
सुधया कदापि असत्यं न उद्यते इति वाक्यं भवति। अधुना पञ्चमम् अभ्यासं पठामः। अधोलिखितवाक्यानि कर्मवाच्ये परिवर्त्यन्ताम्। अस्मिन् अभ्यासि कर्तृवाच्यस्य वाक्यानि प्रदत्तानि सन्ति। एतानि वाक्यानि कर्मवाच्ये परिवर्तनीयानि सन्ति। यथा मालाकारः वृक्षान् सिञ्चति इति कर्तृवाच्यस्य वाक्यं वर्तते। अस्य वाक्यस्य कर्मवाच्ये परिवर्तनं कुर्मः। कर्मवाच्यस्य नियमं तु स्मरन्ति खलु? कर्तरि तृतीया विभक्तिः, कर्मणि प्रथमा विभक्तिः, क्रिया कर्मपदानुरूपा भवति इति। अस्मिन् वाक्ये मालाकारः इति कर्तृपदम् अस्ति। अस्य तृतीया विभक्तिः भवति मालाकारेण इति। वृक्षान् इति कर्मपदम् अस्ति। अस्य प्रथमा विभक्तिः भवति वृक्षाः इति। सिञ्चति इति क्रियापदम् अस्ति। वृक्षाः इति प्रथमा विभक्तेः बहुवचनरूपं वर्तते। अतः सिञ्चति इति क्रियापदस्य कर्मवाच्ये बहुवचनरूपं भवति सिच्यन्ते इति। अधुना क्रमशः अधोलिखितानि वाक्यानि कर्मवाच्ये परिवर्तयामः। प्रथमं वाक्यं वर्तते आरक्षकाः राष्ट्रं रक्षन्ति। अस्य वाक्यस्य कर्तृपदं किम्? अस्य वाक्यस्य कर्तृपदम् आरक्षकाः इति। अस्मिन् वाक्ये कर्मपदं किम्? अस्मिन् वाक्ये राष्ट्रम् इति कर्मपदम्। अस्य वाक्यस्य क्रियापदं किम्? रक्षन्ति इति क्रियापदम्। अधुना एतान् शब्दान् कर्मवाच्ये परिवर्तयामः। आरक्षकाः इति कर्तृपदस्य कर्मवाच्ये किं रूपं भवति? आरक्षकाः इति कर्तृपदस्य कर्मवाच्ये आरक्षकैः इति तृतीया विभक्त्यन्तं पदं भवति। राष्ट्रम् इति कर्मपदस्य कर्मवाच्ये किं रूपं भवति? राष्ट्रम् इति कर्मपदस्य कर्मवाच्ये राष्ट्रम् इति प्रथमान्तं पदं भवति। राष्ट्रम् इति शब्दः नपुंसकलिङ्गे अस्ति। अतः प्रथमा द्वितीया विभक्तेः रूपाणि समानानि भवन्ति। रक्षन्ति इति क्रियापदस्य कर्मवाच्ये किं रूपं भवति? रक्षन्ति इति क्रियापदस्य कर्मवाच्ये रक्ष्यते इति एकवचनान्तं रूपं भवति। रक्षन्ति इति बहुवचनान्तं रूपं वर्तते। रक्ष्यते इति किमर्थम् एकवचनान्तम्? कर्मवाच्ये क्रिया कर्मपदानुरूपा भवति। कर्मपदम् अत्र एकवचनस्य रूपं वर्तते। अतः क्रियापदम् अपि एकवचनस्य अस्ति। पूर्णवाक्यं भवति आरक्षकैः राष्ट्रं रक्ष्यते इति। द्वितीयं वाक्यं वर्तते एकः चन्द्रः तमोहन्ति। अस्मिन् वाक्ये कर्तृपदं किम्? अस्मिन् वाक्ये चन्द्रः इति कर्तृपदम्। एकः इति पदं कस्य विशेषणम्? एकः इति पदं चन्द्रः इति कर्तृपदस्य विशेषणम्। अस्मिन् वाक्ये कर्मपदं किम्? अस्मिन् वाक्ये तमो इति कर्मपदम्। क्रियापदं किम्? अस्मिन् वाक्ये हन्ति इति क्रियापदं वर्तते। अधुना कर्मवाच्ये एतत् वाक्यं परिवर्तयामः। एकः चन्द्रः इत्येतयोः कर्तृपदयोः कर्मवाच्ये एकेन चन्द्रेण इति तृतीयान्तं पदं भवति। तमो इति कर्मपदस्य कर्मवाच्ये तमो इति प्रथमान्तं पदं भवति। हन्ति इति क्रियापदस्य कर्मवाच्ये हन्यते इति एकवचनान्तं पदं भवति। अधुना वाक्यं भवति एकेन चन्द्रेण तमो हन्यते इति। तृतीयं वाक्यं वर्तते माता पुत्रं प्रतीक्षते। अस्य वाक्यस्य कर्मवाच्यं किम्? अस्य वाक्यस्य कर्मवाच्यं भवति मात्रा पुत्रः प्रतीक्ष्यते
इति। अहं पितरौ वन्दे। अस्य वाक्यस्य कर्मवाच्यं किम्? अस्य वाक्यस्य कर्मवाच्यं भवति मया पितरौ वन्द्येते। अधुना वयं षष्ठम् अभ्यासं पठामः। रिक्तस्थानेषु वाच्यपरिवर्तनं क्रियताम्। अस्मिन् अभ्यासे कर्तृवाच्यस्य वाक्यानां कर्मवाच्ये प्रयोगः करणीयः। कर्मवाच्यस्य वाक्यानां कर्तृवाच्ये प्रयोगः करणीयः। क्रोधः ज्ञानं नाशयति इति कर्तृवाच्यस्य वाक्यम्। एतत् वाक्यं कर्मवाच्ये परिवर्तयामः। अस्मिन् वाक्ये कर्तृपदं किम्? अस्मिन् वाक्ये क्रोधः इति कर्तृपदम् अस्ति। कर्मवाच्ये कर्तृपदस्य तृतीया विभक्तिः भवति। क्रोध इति शब्दस्य तृतीया विभक्तिः भवति क्रोधेन इति। अस्मिन् वाक्ये कर्मपदं किम्? अस्मिन् वाक्ये ज्ञानम् इति कर्मपदं वर्तते। कर्मवाच्ये कर्मपदस्य प्रथमा विभक्तिः भवति। ज्ञानम् इति नपुंसकलिङ्गे अस्ति, अतः ज्ञानम् इति शब्दस्य प्रथमा विभक्तिः ज्ञानम् इति एव भवति। अस्मिन् वाक्ये क्रियापदं किम्? अस्मिन् वाक्ये क्रियापदम् अस्ति नाशयति इति। नाशयति इति क्रियापदस्य कर्मवाच्ये क्रियापदं भवति नाश्यते इति। कर्मवाच्यस्य वाक्यं भवति क्रोधेन ज्ञानं नाश्यते इति। रिक्तस्थाने एतत् वाक्यं लिखामः। अग्रिमं वाक्यं पश्यामः। चन्द्रेण तमः हन्यते इति कर्मवाच्यस्य वाक्यम्। अस्य वाक्यस्य कर्तृवाच्ये परिवर्तनं कुर्मः। चन्द्रेण तमः हन्यते। अस्मिन् वाक्ये कर्तृपदं किम्? अस्मिन् वाक्ये चन्द्रेण इति कर्तृपदम् अस्ति। कर्तृवाच्ये कर्तृपदस्य प्रथमा विभक्तिः भवति। चन्द्रेण इति कर्तृपदस्य प्रथमा विभक्तिः भवति चन्द्रः इति। अस्मिन् वाक्ये तमः इति कर्मपदम् अस्ति। कर्तृवाच्ये कर्मपदस्य द्वितीया विभक्तिः भवति। तमः इति कर्मपदस्य द्वितीया विभक्तौ अपि तमः इत्येव रूपं भवति। अस्मिन् वाक्ये हन्यते इति कर्मवाच्यस्य क्रियापदं वर्तते। हन्यते इति क्रियापदस्य कर्तृवाच्यस्य क्रियापदं हन्ति इति भवति। अधुना वाक्यं भवति चन्द्रः तमः हन्ति इति। रिक्तस्थाने एतत् वाक्यं लिखामः। अग्रिमं वाक्यं पश्यामः। भूमिः अन्नं ददाति इति कर्तृवाच्यस्य वाक्यम्। अस्य वाक्यस्य कर्मवाच्ये प्रयोगः करणीयः। भूमिः अन्नं ददाति इति वाक्यस्य कर्मवाच्यं किम्? भूम्या अन्नं दीयते इति भवति। ददाति इति क्रियापदं दा धातोः अस्ति। दा धातोः कर्मवाच्ये दीयते इति क्रियापदं कथं भवति? श्रूयन्ताम्। दा इति धातुः आकारान्तः अस्ति। अत्र आकारस्य स्थाने ईकारः भवति, अतः दीयते इति रूपं भवति। एतेषाम् आकारान्तानां धातूनां दा, धा, स्था, पा, मा, गा, हा, सा इति आकारस्य स्थाने ईकारः भवति। यथा दा धातोः द ई य ते अर्थात् दीयते इति। पा धातोः प ई य ते अर्थात् पीयते इति। स्था धातोः स्थ ई य ते अर्थात् स्थीयते इति। गा धातोः ग ई य ते अर्थात् गीयते इति भवति। दायते, पायते, स्थायते इति कदापि न भवति। अनेन एव प्रकारेण अन्येषु धातुषु अपि भवति। भूम्या अन्नं दीयते इति वाक्यं रिक्तस्थाने लिखामः।
अग्रिमं वाक्यं पश्यामः। छात्रः पाठम् अभ्यस्यति। अस्य वाक्यस्य कर्मवाच्ये प्रयोगः करणीयः। छात्रः पाठम् अभ्यस्यति इति वाक्यस्य कर्मवाच्यं किम्? छात्रेण पाठः अभ्यस्यते। अग्रिमं वाक्यं वर्तते श्रमिकैः वेतनं लभ्यते। अस्य वाक्यस्य कर्तृवाच्ये प्रयोगः करणीयः। श्रमिकैः वेतनं लभ्यते इति वाक्यस्य कर्तृवाच्यं किम्? श्रमिकाः वेतनं लभन्ते इति। अग्रिमं वाक्यं वर्तते अध्यापकाः शिष्यान् परीक्षन्ते। अस्य वाक्यस्य कर्मवाच्ये प्रयोगः करणीयः। अध्यापकाः शिष्यान् परीक्षन्ते इति वाक्यस्य कर्मवाच्यं किम्? अध्यापकैः शिष्याः परीक्ष्यन्ते इति। अग्रिमं वाक्यं वर्तते मित्रेण सहयोगः दीयते। अस्य वाक्यस्य कर्तृवाच्ये प्रयोगः करणीयः। मित्रेण सहयोगः दीयते इति वाक्यस्य कर्तृवाच्यं किम्? मित्रं सहयोगं ददाति इति। अन्तिमं वाक्यं पश्यामः। लता राष्ट्रगीतं गायति। अस्य वाक्यस्य कर्मवाच्ये प्रयोगः करणीयः। लता राष्ट्रगीतं गायति इति वाक्यस्य कर्मवाच्यं किम्? लतया राष्ट्रगीतं गीयते इति। गायति इति क्रियापदस्य गीयते इति क्रियापदं कथम्? गा इति धातुः आकारान्तः अस्ति। आकारान्तानां धातूनाम् आकारस्य स्थाने ईकारः भवति इति। अतः गीयते इति भवति। एवं पञ्चमाभ्यासस्य क-भागे तथा च ख-भागे अस्माभिः कर्तृवाच्यं कर्मवाच्यं च पठितम्। कर्तृवाच्ये कर्तरि प्रथमा विभक्तिः भवति। कर्मणि द्वितीया विभक्तिः भवति। क्रियापदं कर्तृपदानुरूपं भवति। कर्मवाच्ये कर्तरि तृतीया विभक्तिः भवति। कर्मणि प्रथमा विभक्तिः भवति। क्रिया च कर्मपदानुरूपा भवति। अग्रिमे भागे वयं भाववाच्यमिति पठिष्यामः। एषः भागः अत्रैव समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। धन्यवादः।